श्रीमद् वाल्मीकि रामायणं बालकाण्डं षट्सप्ततितमः सर्गः। दाशरथिर्धनुषि शरमारोप्य स्वशरस्य चामोघत्वं प्रतिपाद्य ब्राह्मणत्वात् भार्गवस्य लक्ष्यत्वम् अपनीय कुत्रेमं मुञ्छमिति भार्गवं पप्रच्छ। कृतानुमतिश्च भार्गवस्य तपोर्जितलोकाद्भभञ्ज। भार्गवोऽपि दाशरथिं विष्णुं मत्वा तत्कृतानुमति तपस्तप्तुं महेन्द्रपर्वतं जगाम। श्रुत्वा तुजामदग्न्यस्य वाक्यं दाशरथिस्तदा गौरवाद्यग्निश्च अग्नितक्कतः पितुराममथाब्रवीत्। कृतवानसि यत्कर्म श्रुतवानस्मि भार्गव अनुरुध्यावहमहे ब्रह्मन् पितुरान्नृण्यमास्थितः। वीर्यहीनमिवाशक्तं क्षत्रधर्मेण भार्गव अवजानासि मे तेजः पश्य मेऽद्य पराक्रमम्। इत्युक्त्वा राघवक्रुद्धो भार्गवस्य वरायुधं शरं च प्रतिजग्राह हस्याल्लघुपराक्रमः। आरोप्य स धनु रामः शरं सज्यं चकारः जामदग्न्यं ततो रामं रामक्रुद्धो ब्रवीद्दिदं ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च तस्माच्छक्तो न ते राम मोक्तुं प्राणहरं शरम्। इमां वा तद्वति त्वगतिं राम तपोबलसमर्जितान् लोकान् अप्रतिमान् वापि हनिष्यामीति मे मतिः। न ह्यहं वैष्णवो दिव्यः शरपरपुरञ्जयः मोघः पतति वीर्येण बलदर्पविनाशनः। वरायुधरं रामं द्रष्टुं सर्षिगणाः सुराः पितामहं पुरस्कृत्य समेतास्तत्र सर्वशः। गन्धर्वाप्सरश्चैव सिद्धचारणकिन्नराः यक्षराक्षस नागाश तद्द्रष्टुं महदद्भुतम्। झटीकृते तदा लोके रामे वरधनुर्धरे निर्वीर्यो जामदग्न्योऽसौ रामौ राममुदैक्षत। निर्वीर्यो जामदग्न्योऽसौ रामो राममुदैक्षत। तेजोभिर्गतवीर्यत्वाज्जामदग्न्यो झटीकृतः रामं कमलपत्राक्षं मन्दं मन्दमुवाचः। काश्यपाय मया दत्ता यदा पूर्वं वसुन्धरा विषये मे न वत्स्तव्यम् इति मां काश्यपो ब्रवीत्। सोऽहं गुरुवच कुर्वन् पृथिव्यां न वसे निशां तदा प्रभृति काकुत्स्थ कृता मे काश्यपस्यः। तमिमां मद्गतिं वीर हन्तुं नार्हसि राघव मनोजवं गमिष्यामि महेन्द्रं पर्वतोत्तमं। लोकास्तव प्रतिमा राम निर्जितास्तपसा यत्मया जहितान् चरमुख्येन मा भूत्कालस्य पर्ययः। अक्षय्यं मधुहन्तारं जानामि त्वां सुरेश्वरं धनुषोऽस्य परामर्शात् स्वस्ति तेऽस्तु परन्तप। एते सुरगणाः सर्वे निरीक्षन्ते समागताः त्वामप्रतिमकर्माणम् अप्रतिद्वन्द्वमाहवे। न चेयं तव काकुत्स्थ व्रीढा भवितुमर्हसि त्वया त्रैलोक्यनाथेन यदहं विमुखीकृतः। शरमप्रमिमं राम मोक्तुमर्हसि सुव्रत। शरमोक्षे गमिष्यामि महेन्द्रं पर्वतोत्तमम्
तथा ब्रुवति रामे तु जामदग्ने प्रतापवान् रामो दशरथि श्रीमान् चिक्षेप शरमुत्तमम् सहतान् दृश्य रामेण सर्वान् लोकान् तपसार्जितान् जामदग्न्यो जगामाशुं महेन्द्रं पर्वतोत्तमम् ततो वितिमिरा सर्वा दिशश्चोपदिशस्तथा सुरा सर्षिगणा रामं प्रशशंसुर् उदायुधम् रामं दाशरथिं रामो जामदग्न्यप्रपूजितः ततः प्रदक्षिणीकृत्य जगामात्मगतिं प्रभुः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षट्सप्ततितमः सर्गः।